श्रीगुरुभ्यो नमः। हरिः ओम। भो प्रियाः संस्कृताध्ययननिरताः, गतेषु प्रस्तुतीकरणेषु प्रथमाविभक्तेः, द्वितीयाविभक्तेः, तृतीयाविभक्तेः च उपयोगं कुत्र कुर्मः, कदा कुर्मः इति विषये ज्ञातवन्तः। अद्य चतुर्थी विभक्तेः विचारं जानीमः। तदादौ प्रार्थनया आरम्भं कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। अद्य वयं विभक्तेरभ्यासः इत्यस्यां मालिकायां चतुर्थी विभक्तेः रूपाणि, चतुर्थी विभक्तेः रूपाणाम् उपयोगः कुत्र भवति, वाक्ये चतुर्थी विभक्ति पदानाम् उपयोगं कथं कुर्मः इति जानीमः। चतुर्थी विभक्तिः, तदादौ चतुर्थी विभक्तेः शब्दरूपाणि वयं जानीमः। आदौ अजन्तपुंलिङ्गशब्दानां रूपाणि कथं भवन्ति इति जानन्तु। गजाय गजाभ्यां गजेभ्यः, कपये कपिभ्यां कपिभ्यः, पशवे पशुभ्यां पशुभ्यः, पित्रे पितृभ्यां पितृभ्यः, कर्त्रे कर्तृभ्यां कर्तृभ्यः, राये राभ्यां राभ्यः, सख्ये सखिभ्यां सखिभ्यः, गवे गोभ्यां गोभ्यः। इदानीम् अजन्तस्त्रीलिङ्गशब्दानां रूपाणि जानन्तु। चतुर्थी विभक्तौ बालिकायै बालिकाभ्यां बालिकाभ्यः, श्रुतये श्रुतिभ्यां श्रुतिभ्यः, नद्यै नदीभ्यां नदीभ्यः, लक्ष्म्यै लक्ष्मीभ्यां लक्ष्मीभ्यः, धेनवे धेनुभ्यां धेनुभ्यः, वध्वै वधूभ्यां वधूभ्यः, मात्रे मातृभ्यां मातृभ्यः, स्वस्रे स्वसृभ्यां स्वसृभ्यः। अधुना अजन्तनपुंसकलिङ्गशब्दानां परिचयं प्राप्नुमः। चतुर्थी विभक्तौ गृहाय गृहाभ्यां गृहेभ्यः, वारिणे वारिभ्यां वारिभ्यः, अस्त्ने अस्थिभ्यां अस्थिभ्यः, मधुने मधुभ्यां मधुभ्यः, धात्रे धातृभ्यां धातृभ्यः, वस्तुने वस्तुभ्यां वस्तुभ्यः। सम्प्रति पुल्लिङ्गसर्वनामशब्दानां रूपाणि चतुर्थी विभक्तौ एवं भवन्ति इति जानन्तु। तस्मै ताभ्यां तेभ्यः, एतस्मै एताभ्याम् एतेभ्यः, अमुष्मै अमूभ्याम् अमूभ्यः, अस्मै आभ्याम् एभ्यः, कस्मै काभ्यां केभ्यः, सर्वस्मै सर्वाभ्यां सर्वेभ्यः, तुभ्यं ते युवाभ्यां वां युष्मभ्यं वः, मह्यं मे आवाभ्यां नौ अस्मभ्यं नः। यथा भवन्तः जानन्ति, अस्मद् युष्मत् शब्दौ त्रिलिङ्गकौ भवतः। सम्प्रति स्त्रीलिङ्गसर्वनामशब्दानां रूपाणि जानीम। चतुर्थी विभक्त्यां तस्यै ताभ्यां ताभ्यः, एतस्यै एताभ्याम् एताभ्यः, अमुष्यै अमूभ्याम् अमूभ्यः, अस्यै आभ्याम् आभ्यः, कस्यै काभ्यां काभ्यः, सर्वस्यै सर्वाभ्यां सर्वाभ्यः, तुभ्यं ते युवाभ्यां वां युष्मभ्यं वः, मह्यं मे आवाभ्यां नौ अस्मभ्यं नः। अधुना पश्यन्तु, चतुर्थी विभक्तेः शब्दरूपाणि नपुंसकलिङ्गसर्वनामशब्दाः। तस्मै ताभ्यां तेभ्यः, एतस्मै एताभ्याम् एतेभ्यः, अमुष्मै अमूभ्याम् अमीभ्यः, अस्मै आभ्याम् एभ्यः, कस्मै काभ्यां केभ्यः, सर्वस्मै सर्वाभ्यां सर्वेभ्यः, तुभ्यं ते युवाभ्यां वां युष्मभ्यं वः, मह्यं मे आवाभ्यां नौ अस्मभ्यं नः। अग्रे
वयं हलन्तपुंलिङ्गशब्दानां रूपाणि पश्यामः। भवते भवद्भ्यां भवद्भ्यः, राज्ञे राजभ्यां राजभ्यः, प्राणिने प्राणिभ्यां प्राणिभ्यः, यूने युवभ्यां युवभ्यः, महते महद्भ्यां महद्भ्यः, तादृशे तादृग्भ्यां तादृग्भ्यः, विदुषे विद्वद्भ्यां विद्वद्भ्यः, वेधसे वेधोभ्यां वेधोभ्यः। सम्प्रति हलन्तस्त्रीलिङ्गशब्दाः एवं भवन्ति इति जानन्तु। दिवे द्युभ्यां द्युभ्यः, गिरे गीर्भ्यां गीर्भ्यः, वाचे वाग्भ्यां वाग्भ्यः, प्रावृडे प्रावृड्भ्यां प्रावृड्भ्यः, सरिदे सरिद्भ्यां सरिद्भ्यः, आशिषे आशीर्भ्याम् आशीर्भ्यः, आपदे आपद्भ्याम् आपद्भ्यः, सीम्ने सीमभ्यां सीमभ्यः। अग्रे वयं हलन्तनपुंसकलिङ्गशब्दानां रूपाणि पश्यामः। अत्र चतुर्थी विभक्तौ ब्रह्मणे ब्रह्मभ्यां ब्रह्मभ्यः, अह्ने अहोभ्याम् अहोभ्यः, जगते जगद्भ्यां जगद्भ्यः, मनसे मनोभ्यां मनोभ्यः, हविषे हविर्भ्यां हविर्भ्यः, धनुषे धनुर्भ्यां धनुर्भ्यः। इतोपि कानिचन रूपाणि भवन्तः अभ्यासं कुर्वन्तु। इदानीं चतुर्थीविभक्तिरूपाणां वाक्यप्रयोगः वाक्याभ्यासञ्च कुर्मः। प्रथमः नियमः अत्र स्मर्तव्यः। सामान्यवाक्येषु सम्प्रदानकारकसंज्ञकं पदं चतुर्थीविभक्त्यन्तं भवेत् इति। सम्प्रदानकारकसूचकं पदं चतुर्थ्यां विभक्तौ भवेत्। यथा पिता पुत्राय फलं ददाति। अत्र पिता इति कर्तृपदं, फलम् इति कर्मपदं, ददाति इति क्रियापदं। पुत्रः इति शब्दः ददाति इति क्रियापदेन कथम् अन्वेति इत्युक्ते सम्प्रदानकारकत्वेन अन्वेति। अतः पुत्रशब्दस्य चतुर्थी विभक्तिः अत्र उक्ता। अग्रिमम् उदाहरणं पश्यत। अम्बा पुत्र्यै अम्बरम् अयच्छत्। अम्बा अयच्छत्, कस्यै अयच्छत्? पुत्र्यै अयच्छत्। सम्प्रदानकारकत्वात् चतुर्थी विभक्तिः प्रयुक्ता पुत्री शब्दस्य। यथा वा भक्ताः हरये पुष्पाणि अर्पयन्ति। हरिशब्दस्य चतुर्थी विभक्तेः रूपं हरये। अग्रिमम् उदाहरणं। राजा मन्त्रिणे खड्गमयच्छत्। राजा अयच्छत्, कस्मै? मन्त्रिणे अयच्छत्। मन्त्रिणे इति चतुर्थी रूपम्। शिष्याः गुरवे दक्षिणां ददति। शिष्याः ददति, यच्छन्ति, कस्मै? गुरवे दक्षिणां यच्छन्ति। गुरवे इति चतुर्थी रूपम्। धनिकः भिक्षुकेभ्यः धनं वितरति। धनिकः केभ्यः धनं वितरति? भिक्षुकेभ्यः। अत्र सम्प्रदानकारकत्वात् चतुर्थी विभक्तिः प्रयुक्ता। अग्रिमः कश्चन नियमः स्मर्तव्यः। रोचते, स्पृहयति, क्रुध्यति, द्रुह्यति, ईर्ष्यति, असूयति, एतेषां योगे चतुर्थी विभक्तिः प्रयोक्तव्या। अयं नियमः सदापि स्मर्तव्यः वाक्यप्रयोगावसरे। यथा मह्यम् आम्रफलं रोचते। रोचते इति विशिष्टं पदमस्ति। अतः कस्मै रोचते? मह्यम् आम्रफलं रोचते। मह्यम् इति चतुर्थी विभक्तेः रूपम्। बालिकाः पुष्पेभ्यः स्पृहयन्ति। केभ्यः स्पृहयन्ति? पुष्पेभ्यः स्पृहयन्ति। स्पृहयन्ति इति पदस्य कारणात् चतुर्थी विभक्तिः प्रयुक्ता। कंसः कृष्णाय क्रुध्यति। कृष्णाय इति चतुर्थी विभक्तिरूपं, क्रुध्यति इति पदस्य कारणात्। द्रोणादयः अभिमन्यवे द्रुह्यन्ति। द्रोहं कुर्वन्ति। अभिमन्यवे
इति चतुर्थी विभक्तेः रूपं। कर्णः अर्जुनाय ईर्ष्यति, ईर्ष्यति इति विशिष्टं पदं। मन्दमतिः बुद्धिमते असूयति, मन्दमतिः अस्ति सः बुद्धिमते असूयति। एतेषु वाक्येषु उपर्युक्तनियममनुसृत्य चतुर्थी विभक्तिः प्रयुक्ता इति स्मर्तव्यम्। अग्रिमं नियमं जानीमः। नमः, स्वस्ति, स्वाहा, स्वधा, अलं, वषट्, हितम् इत्येषां शब्दानां योगे, एतादृशानां शब्दानां योगे इत्यपि स्वीकर्तव्यः चतुर्थी विभक्तिः भवेत्। चतुर्थी विभक्तेः उपयोगः कर्तव्यः। ओं गणेशाय नमः इत्येकम् उदाहरणमत्र अस्ति। गणेशाय चतुर्थी विभक्तिः, यतः नमः इति शब्दस्य सम्बन्धः अत्र अस्ति गणेशशब्देन साकम्। श्रीसरस्वत्यै नमः उदाहरणान्तरं दत्तम्। अग्रिमम् उदाहरणं पश्यत। श्रीगुरुभ्यो नमः। गुरुभ्यो इति चतुर्थी विभक्तेः बहुवचनरूपं। सर्वेभ्यः स्वस्ति, सर्वेभ्यः स्वस्ति इति प्रसिद्धम् उदाहरणम्। अग्रिमम् उदाहरणम् अग्नये स्वाहा इति। यज्ञकर्मसु प्रयुक्तं वाक्यमिदम्। अग्नये स्वाहा इति। पितृभ्यः स्वधा, पितृभ्यः स्वाहा इति स्थाने स्वधा इति शब्दः प्रयुज्यते। अग्रिमम् उदाहरणं पश्यन्तु। भीमो बकाय अलं, भीमः बकाय अलं पर्याप्तं, सः बकस्य विषये सः सम्यक् जानाति अथवा बकस्य नियन्त्रणे सः समर्थः इत्यस्मिन् अर्थे वाक्यं प्रयुक्तम्। इन्द्राय वषट्, इन्द्राय वषट्। बालाय हितं क्षीरं, बालाय हितं भवति क्षीरं दुग्धं। रोगिणे हितम् औषधं, रोगिणे इति चतुर्थी विभक्त्यन्तं पदम्। एवं संस्कृतसम्भाषणावसरे भिन्नभिन्नविभक्तीनाम् उपयोगं प्रयोगं वयं कुर्मः। तदवसरे कुत्र कुत्र का का विभक्तिः प्रयोक्तव्या इति ज्ञानम् अत्यन्तम् आवश्यकम्। एतादृशविषयेषु एतादृशान् पाठान् भवन्तः पुनः पुनः पश्यन्तु, स्मरन्तु, अध्ययनं कुर्वन्तु, सदा वदन्तु वदामि संस्कृतं नमामि भारतम् इति श्रेष्ठं मन्त्रं। धन्यवादः। पुनः पञ्चमी विभक्तेः प्रयोगः कुत्र भवति, पञ्चमी विभक्तेः रूपाणि कथं भवन्ति इति विचारं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं शुभमस्तु।